लिंग भूयस्वाद तद्धि बलीय तदपि लिंग भूयस्वाधिकरणम इदम अधिकरणम प्रसंगाद आगतम। पूर्वस्मिन् अधिकरणे दहर विद्या विचार कृतः, इदानीमपि दहर विद्यायाः एव विचार कृतः इति कृत्वा संगतिः। तैत्तिरीयके दहर विद्या उक्ता वर्तते, तत्रापि दहरं गगनं विशोकः तस्मिन् यदन्तस्तदुपासितव्यम् यद्वेदादौ स्वरः प्रोक्तः वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्य महेश्वरः सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् इति। तत्र दहर विद्या दहरं विपापं परमेश्वरभूतम् इति दहर विद्यायाः निरूपणानन्तरं सहस्रशीर्षं देवम् इति पठितमस्ति। तत्र सोक्षरः परमस्वराट् इति पर्यन्तं पठितम्। तत्र संशयः इदानीं वर्तते, सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् इति अस्ति किल, तत्र उपास्य आकाराः उक्ताः, एतदाकारविशिष्टत्वेन परमात्मा उपास्यः, तत्र कस्यापि संशयः नास्ति। दहरविद्याशेषभूतः अयं वाक्यविशेषः, उत सर्वविद्यायाम् अयं वाक्यविशेषः शेषभूतः इति विचारः अस्मिन् अधिकरणे क्रियते। पूर्वप्रकृतविद्यया एकविद्यात्वेन तदुपास्यविशेषनिर्धारणम् अनेन क्रियते। पूर्वप्रकृतविद्या दहरविद्या तया विद्यया एकवाक्यत्वं स्वीकृत्य तत्र उपास्यः कः इति प्रश्नः। दहराकाशः दहरं विपापं परमेश्वरभूतम् इत्युक्तं किल, दहरं विपापं परमेश्वरभूतम् यत्पुण्डरीकं पुरमध्यसंज्ञस्थं तत्रापि दहरं गगनं विशोकः इत्यस्ति किल, तत्रापि दहरं गगनं विशोकः इति तत्र उपास्यं वस्तु उक्तं, दहरं परं विशोकः इति। तस्मिन् यदन्तः तदुपासितव्यं, तत्रापि एकशेषः तदुपासितव्यम् इत्यत्र। इदानीं पश्यन्तु, उपास्यविशेषः अनेन वाक्येन निर्धार्यते वा न वा इति विचारः। पूर्वं किम् उक्तम्? गुणविशेषविशिष्ट दहराकाशः उपास्यः इत्युक्तम्। सः दहराकाशः कः इति चेत् सहस्रशीर्षः, सहस्रशीर्षं देवम् इत्यस्ति किल, सहस्रशीर्षः देवः, विश्वाक्षः विश्वशम्भुः इति नारायणः इति निर्णीयते इति पूर्वपक्षः। सिद्धान्ती वदति सर्ववेदान्त उदित परविद्याः सन्ति किल, सर्ववेदान्तेषु उक्ताः परविद्याः। परविद्या नाम दृष्टिविधि व्यावृत्तिः क्रियते, दृष्टि उपासनव्यावृत्त्यर्थं परविद्या इत्युच्यते। सर्ववेदान्त उदिताः परविद्याः, तासु परविद्यासु उपास्यविशेषनिर्धारणम् अनेन क्रियते। उपास्यविशेषनिर्धारणम् अनेन क्रियते इति सिद्धान्तः। तत्र पूर्वपक्षी वदति दहरविद्या उपास्यविशेषनिर्धारणम् अनेन क्रियते, कुतः? प्रकरणात्। अस्मिन् अधिकरणे प्रकरणात् पूर्वपक्षः वाक्येन निर्णय सिद्धान्तः। किं प्रकरणम्? पूर्वस्मिन् अनुवाके दहरविद्या प्रस्तुता, दहरं विपापं परमेश्वरभूतं यत्पुण्डरीकं पुरमध्यसंगस्थं तत्रापि दहरं गगनं विशोकः तस्मिन् यदन्तः तदुपासितव्यम् इति। अस्मिष्टनुवाके तदेव अत्र उच्यते, पद्मकोशप्रतीकाशम् हृदयम् चाप्यधोमुखम् इत्यादिना हृदयपुण्डरीकम् उच्यते।
तथा च अयम् नारायणानुवागः दहर विद्या उपास्य विशेष निर्धारणार्थ दहर विद्या उपास्य निर्धारणार्थ इति हेतुद्वयेन ज्ञायते। प्रधान हेतु प्रकृतत्वम् तदा सह अनुवागः पूर्वं वर्तते तत् प्रकृत्य इदम् उक्तम् प्रधान हेतु प्रकरणम् प्रधान हेतु द्वितीय हेतु तत्र यद् हृदय पुण्डरीकम् उक्तम् तद् हृदय पुण्डरीकम् पद्मम् पद्मकोश प्रतीकाशम् हृदयञ्चाप्यधोमुखम् इति ग्रन्थेन इति वाक्येन अत्रापि उच्यते। एवं प्राप्ते प्रचक्ष्मे लिङ्गभूयस्त्वात् इति लिङ्गभूयस्त्वात् लिङ्गभूयस्त्वात् तद्धि बलीयस्तदपि इति सूत्रम्। निखिल परविद्योपास्य विशेष निर्धारणार्थत्वम् अस्य नारायणानुवाकस्य स्वीकर्तव्यम्। निखिल परविद्या उपास्य विशेष निर्धारणार्थत्वम् अस्य नारायणानुवाकस्य स्वीकर्तव्यम्। तत्र बहूनि लिङ्गानि वर्तन्ते कथम् इति चेत् परविद्याः बह्यः सन्ति तत्र अक्षरशब्दः वर्तते। अक्षरशब्दः मुण्डके वर्तते मुण्डके अक्षरविद्या वर्तते अत्र अक्षरशब्देन परमात्मा उक्तः। तत्र शिवशब्देन परमात्मा उक्तः वर्तते श्वेताशतर उपनिषदि शिव एव केवलः इति। शम्भुराकाशमध्ये ध्येयः इति शम्भुशब्देन अत्र परमात्मनः उच्चारणं कृतमस्ति अथर्वशिखायां। परब्रह्मशब्दः वर्तते परं ब्रह्म इति शब्दः वर्तते। परज्योति परं ज्योति इति शब्दः वर्तते। परतत्त्वम् इति शब्दः वर्तते। किं तत्तत्त्वं परं तत्त्वम् इति तत्त्वशब्दः वर्तते। परमात्मा इति शब्दः वर्तते। एतादिशब्दैः निर्दिष्टम् उपास्यं वस्तु तत्र तत्र परविद्यासु निर्दिष्टं वस्तु तैरेव शब्दैः अनूद्य नारायणत्वेन उच्यते। अत्र अक्षरादयः शब्दाः स्वं स्वम् अर्थं प्रतिपादयन्ति। ते च शब्दाः अत्रापि सन्ति तैः शब्दैः अक्षरादयः अनूदिताः अनूदितेषु तेषु नारायणत्वं विधीयते। कोऽर्थः अक्षरशब्दवाच्यः नारायणः शिवशब्दवाच्यः नारायणः इति। तत्र भूयांसि लिङ्गानि दृश्यन्ते इति लिङ्गशब्दः चिह्नपर्यायः इति व्याख्यानं भवति। लिङ्गं नाम श्रुतिलिङ्गादिस्थले लिङ्गशब्दः वर्तते किल तत् लिङ्गम् अत्र नोच्यते। लिङ्गशब्दः चिह्नपर्यायः चिह्नानि सन्ति। भूयसीषु विद्यासु श्रुतान् अनूद्य नारायणत्वविधानभूयस्त्वम् नारायण एव सर्वविद्यासु उपास्यम् अस्थूलत्वादि विशेषित आनन्दादिगुणकम् परम् ब्रह्मेति विशेषनिर्णये भूयो बहुतरम् लिङ्गम् भवति। अत्र भूयसीषु विद्यासु श्रुतान् शब्दान् अनूद्य तदर्थेषु नारायणत्वविधानम् अस्ति किल नारायणत्वविधानमात्रम् नास्ति। नारायणत्वविधानभूयस्तु नारायणः नारायणपरम् ब्रह्म तत्त्वनारायणः परः नारायणपरो ज्योतिः आत्मा नारायणः परः। नारायणत्वविधानमपि एकवारं न
भूयो भूय तेन किं ज्ञायते इति चेत् सर्व विद्यासु उपास्यं वस्तु अस्थूलत्वादि विशेषितम् अक्षरधियां तु अवरोध सामान्य तद्भावाभ्याम् औपसदवत् तदुक्तम् इत्युक्तं किल अस्थूलत्वादिकं सर्व विद्यासु अनुवर्तनीयम् तथैव आनन्दादय प्रधानस्य आनन्दत्वादिगुण विशिष्टम् सर्व विद्यासु यदु ब्रह्म उप अनुवृत्तं वर्तते तद्ब्रह्म नारायण इति ज्ञायते तथा विशेष निर्णये भूयो बहुतरं लिंगं भवति लिंगशब्दस्य चिन्नपर्यायः चिन्नभूतं वाक्यं बहुतरं अस्ति इत्यर्थः भगवते भाषितं लिंगं नाम अत्र वाक्यम् इति तद्धि प्रकरणात् बलीयः वाक्यं प्रकरणात् बलीयः किल वाक्यं प्रकरणात् बलीयः ते वाक्यं प्रकरणात् बलीयः इति कुत्र उक्तम् लिंगभूयस्त्वात् लिंगानां चिह्नानां वाक्यानां भूयस्त्वात् भूयस्त्वात् किं भवति सर्वविद्या सर्वविद्योपास्य विशेष निर्धारणार्थत्वमेव इति अत्र स्वापनं तद्धि बलीयः तद्धि वाक्यञ्च बलीयः अथवा हि शब्दः हेतौ यतः वाक्यं प्रकरणात् बलीयः तदप्युक्तं तदपि सूत्रे तदपि तस्य तदप्युक्तं प्रथमकाण्डे श्रुतिलिङ्गवाक्यप्रकरणस्थानसमाख्यानां समवाये पारदौर्बल्यम् अर्थविप्रकर्षात् इति पारदौर्बल्यं नाम परस्य दुर्बलत्वं समवायः इति शब्दः वर्तते अर्थविप्रकर्षः इति शब्दः वर्तते समवायशब्दार्थः मया उक्तः विरोधे सति एकार्थवृत्ति विरोधे सति एकविषयकत्वं समवायशब्दार्थः विरोधः नास्ति चेत् विरोधः नास्ति चेत् प्रबलदुर्बलभावः कः आगच्छति अयं समवायशब्दार्थः विरोधघटितः कौस्तुभे तथैव व्याख्यातम् अर्थविप्रकर्षादिति अर्थविप्रकर्षास्तु ज्ञायते तत्र अर्थस्तावत् विप्रकृष्टः वर्तते लिङ्गेन श्रुतिः कल्पनीया अर्थो नाम विनियोगः विनियोगः विप्रकृष्टः भवति श्रुत्या विनियोगः क्रियते चेत् झटिति भवति लिङ्गादिना भवति चेत् कल्पयित्वा भवति इति कृत्वा विलम्बः भवति यत्तूक्तं पद्मकोशप्रतीकाशम् इत्यादि वचनम् तत्र पद्मकोशप्रतीकाशम् इत्यादि वचनं दहरविद्याशेषत्वम् उपोद्बलयति इति उपोद्बलकं भवति पद्मकोशप्रतीकाशम् इत्यादि वचनं तत् महाभाष्ये उपोद्बलकशब्दार्थः उक्तः उपोद्बलकम् इति प्रयोगः क्रियते किल महाभाष्ये एव कैयटे कैयटे उपोद्बलकम् इति सर्वत्र उच्यते इदम् उपोद्बलकम् इति उत्कृष्टं बलकम् उद्बलकम् नाम प्रत्यक्षप्रमाणम् इत्यर्थः प्रत्यक्षप्रमाणम् इत्यर्थः उपोद्बलकं नाम तत् सहकारिप्रमाणम् इत्यर्थः सहकारिप्रमाणम् तत्र समाधानं वदति बलीयसा वाक्यरूपेण प्रमाणेन सर्वविद्योपास्य निर्धारणार्थत्वम् अस्य नारायणानुवाकस्य अवधृतं चेत् दहरविद्यायामपि तस्यैव नारायणस्य उपास्यत्वेन तद्वचनोपपत्तेः दहरविद्यायामपि तस्यैव नारायणस्य उपास्यत्वेन
तद्वचनोपपत्ते इति तत्र उच्यते न च सहस्रशीर्षम् इत्यादि द्वितीया निर्देशेन पूर्ववाक पूर्वानुवाक उदित उपासिना सम्बन्ध शङ्कनीयः इति अत्र वदति सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वसम्भवम् इति द्वितीयान्तप्रयोगः एव वर्तते पूर्ववाक्ये तु उपासनम् उक्तमस्ति उपासनं तु कर्मसापेक्षम् अत्र द्वितीयान्तप्रयोगः वर्तते सहस्रशीर्षम् देवम् इति अतः तत्र समन्वयः क्रियताम् तत्र समन्वयः क्रियताम् ज्ञायते वा तत्र वदति तत्र कथं समन्वयः भवति तत्र उपासीत इति नास्ति किल तत्र उपासीत इति नास्ति कृत्प्रत्ययः वर्तते तस्मिन् यदन्तः तदुपासितव्यम् इति उपासिगतकृत्प्रत्ययेन उपास्यस्य कर्मणः अभिहितत्वात् तदुपास्ये द्वितीया न भवति सहस्रशीर्षो देवः विश्वाक्षव विषशम्भुव विषशम्भुः इति भवति चेत् सम्भवति उपासितव्यम् इत्युक्तम् उपासितव्यम् किम् इति चेत् प्रथमान्तप्रयोगः कर्तव्यः अत्र द्वितीयान् कृत्पत्तेन कर्म अभिहितं वर्तते अभिहिते कर्मणि किं भवति प्रथमाविभक्तिर्भवति कर्मण्यभिहिते प्रथमाविभक्तिर्भवति विश्वमेवेदं पुरुषः तत्त्वं नारायणः परः इत्यादि प्रथमानिर्देशाच्च प्रथमार्थे द्वितीया वेदितव्या स्वास्थ्यम् विश्वमेवेदं पुरुषः तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरं शाश्वतकं शिवमच्युतम् इति अस्ति किल विश्वमेवेदं पुरुषः इति प्रथमान्तनिर्देशः वर्तते अनन्तरं पतिं विश्वस्यात्मेश्वरम् इत्यत्र द्वितीयनिर्देशः वर्तते तद्भवतु विश्वमेवेदं पुरुषः तत्त्वन्नारायणः परः इत्यस्ति किल तत्त्वन्नारायणः परः इत्यादौ प्रथमानिर्देशः वर्तते तस्मिन्नेव अनुवाके एवञ्च सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् इत्यत्र द्वितीया प्रथमार्थे वक्तव्या अन्तर्बहिश्च तत्सर्वं व्याप्यनारायणः स्थितः तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवस्येन्द्र सोऽक्षरः परमस्वराट् इत्यादि निर्देशाः तत्रैव सन्ति तत्रैव सन्ति अत्र भाष्यकारेण किं कृतम् सोऽक्षरः परमस्वराट् इत्युक्त्वा ऋतकम् सत्यम् परम् ब्रह्म पुरुषम् विश्वसम् पुरुषम् कृष्णपिङ्गळम् इत्यस्ति किल तदपि वाक्यम् तत्र वर्तते तदपि वाक्यम् तत्र वर्तते अनन्तरमेव आदित्यो वा एष एतन्मण्डलम् तपति इत्यस्ति वस्तुतः अयम् नारायणानुवाकः तत्र पठितः नारायणवाक अनन्तरम् अनुवाकसमाप्त्यनन्तरम् एकम् वाक्यम् मृतकम् सत्यम् परम् ब्रह्म पुरुषम् कृष्णपिङ्गळम् ऊर्धरे तम्बिरूपाक्षम् विश्वरूपाय वै नमः तदपि अस्ति वा न आदित्यो वा एष एतन्मण्डलम् तपति इति वर्तते परन्तु भगवता सोऽक्षरः परमस्वराट् इति पर्यन्तमेव अत्र नारायणानुवाकशब्देन स्वीकृत्य विचारः कृतः तदपि युक्तमेव यतः नारायणानुवाकः तावत्पर्यन्तमेव वर्तते अत्र पश्यतु सब्रह्मा सशिवस्तेन्द्रसोऽक्षरः परमस्वराट् इति निर्देशैः सर्वस्मात् परः नारायण एव सर्वत्र उपास्या इति निर्णीयमानत्वाच्च प्रथमार्थे द्वितीया इति निश्चीयते एवञ्च बहुभिः वाक्यैः अत्र वर्तमानैः सर्वस्मात् परः नारायण एव इति निश्चितम् तत्र लिङ्गभूयस्त्वाधिकरणे विषयद्वयम् वर्तते अत्र नारायणः एव सर्वत्र उपास्यः इति एकः विषयः अस्मिन् अनुवाके नारायणस्यैव पारम्यम् लभ्यते सर्वपरत्वम् सर्वस्मात् परत्वम् लभ्यते इति हेतोरपि सर्वस्मात् परस्यैव उपास्यत्वमुक्तमस्ति जगत्कारणमेव उपास्यम्
जगत् कारणं किञ्चित् उपास्यन्तु तदतः अपेक्षया भिन्नम् इति नास्ति किल, तत् जगत्कारणमेव उपास्यं तदेव प्राप्यम्, परमतस्यैतोन्मान इत्यत्र अयमेव निर्णयः कृतः। अतः सः निर्णयः कृतश्चेत् सर्वस्मात् परत्वम् अत्र नारायणस्य उच्यते चेत् तस्यैव उपास्यत्वं वक्तव्यम्। अत्र प्रथमान्ते द्वितीया उच्यते चेत् पूर्वपक्षसाधनं भवति किल, द्वितीया अनुपपत्तिः इति पूर्वम् उक्तम्, अनन्तरं सर्वत्र द्वितीया इदानीं किं द्वितीया अनुपपत्तिः, द्वितीया अनुपपत्तिः इति अस्माकम् अनुकूलं तद्वर्तते। कथमिति चेत् यदि द्वितीया भवति तर्हि यदि द्वितीया भवति तत्र उपासीत इति यदि भविष्यति तर्हि तत्रैव अन्वेति इति वक्तुं शक्यते, अन्यत्र नान्वयात् नान्वयात् तदानीमपि अन्यत्र अन्वयार्थं तत्र प्रयत्नः कर्तुं शक्यते, परन्तु अन्यत्र अन्वयः किञ्चित् कठिनः। इदानीं तत्र प्रथमार्थे द्वितीया इति यदि भवति तत्र किम् उक्तम्? नारायणः परतत्वम् इति उक्तं, तस्मिन् अनुवाके नारायणस्य परत्वम् उक्तं, नारायणः परतत्वम् इत्युक्तम्। कीदृशः कथं परतत्वम् उक्तम्? अक्षरादिशब्दैः अनूद्य परत्वमुक्तम्, सर्वतत्र तत्र तत्र उपास्यतया निर्दिष्टाः अक्षरादयः अनूदिताः, तत्र नारायणत्वम् उक्तम्। तर्हि किम् आयाति? सर्वविद्यासु नारायणः एव उपास्यः इति लभ्यते। सर्वविद्याशेषत्वं तावत् प्रथमापक्षे एव सम्भवति, अत एव प्रथमार्थे द्वितीया इति उक्तम्। इदम् अधिकरणं यद्यपि लघु भवति तथापि अस्मिन् अधिकरणे सिद्धान्तविचारः महान् वर्तते। पूर्वविकल्पः प्रकरणात् स्यात् क्रियामानस्तवत्। पूर्वविकल्पाधिकरणम् वाजसमेयके शतपथब्राह्मणे अग्निरहस्यम् इति एकः भागः वर्तते। तत्र मनश्चितः, वाक्चितः, प्राणचितः, चक्षुश्चितः, श्रोत्रचितः, कर्मचितः, अग्निचितः इति अग्नयः श्रूयन्ते, मनश्चिदादयः अग्नयः श्रूयन्ते। तत्र मनश्चित् इति शब्दः वर्तते किल, कर्मणि अग्न्याख्यायाम्, कर्मणि अग्न्याख्यायाम् इति सूत्रम्। तत्र तेन सूत्रेण मनः चीयते इत्यर्थे क्विप् प्रत्यये सति मनश्चित् इति सम्पद्यते, शेनचित् इतिवत् मनश्चित् इति क्युप् प्रत्ययान्तः शब्दः। क्युप् प्रत्ययस्तावत् कर्तर्येव भवति, मनः चीयते इत्यर्थे मनश्चित् इति अत्र प्रयोगः भवति। वाजसनेयके अग्निरहस्ये मनश्चिदादयः अग्नयः श्रूयन्ते, मनश्चितः, वाक्चितः, प्राणचितः, चक्षुश्चितः, श्रोत्रचितः, कर्मचितः, अग्निचितः इति। तत्र संशयः, मनश्चिदादयः साम्पादिकत्वेन विद्यारूपाः अग्नयः क्रियामयकृत्वन अनुप्रवेशेन क्रियारूपाः, आहोस्वित विद्यामयकृत्वन अनुप्रवेशेन विद्यारूपाः वा इति विषयः। क्रियामयः क्रतुः,
विद्यामय क्रतुः नाम उपासना, क्रियामय क्रतुर नाम यज्ञादिः। तत्र मनश्चिदादयः ये अग्नयः ते विद्यारूपाः विद्यारूपाः इत्यत्र तु संशयः नास्ति। मनश्चिदादीनाम् अग्नीनां विद्यारूपत्वे विप्रतिपत्तिः नास्ति। कुतः? मनः चीयते तत्र मनश्चिदादयः अग्नयः इति एकः विषयः, एते अग्नयः विद्यारूपाः इति द्वितीयः विषयः। विद्यारूपत्वे संशयः नास्ति। मनः चीयते इति व्युत्पत्तिः कृता। चीयते इति चित् तत्र अग्निः चीयते, तत्र अग्निशब्देन स्थण्डिलः गृह्यते। यत्र अग्निः भवति अग्नि आधारः यः सः स्थण्डिलः इत्युच्यते। स्थण्डिलस्य अग्निशब्देन व्यवहारः पूर्वमीमांसायां नाम चयनम् इत्युच्यते किल, चयनस्य अग्निः इति व्यवहारः। मनश्चित् अग्निः इत्युक्तौ होमाधारः इत्यर्थः। होमाधारः इत्यर्थः होमाधारः तत्र अग्न्याधारः इत्यर्थः। होमस्थानम् होमाधारः इति न अग्न्याधारः यः वर्तते स एव अत्र अग्निशब्देन उच्यते। इदानीं पश्यामः मनस् इति साम्पादिकत्वेन इत्युक्तम्। सम्पादम् अर्हति इति साम्पादिकः, सम्पादितः इत्यर्थः। मनश्चिदादयः साम्पादिकत्वेन विद्यारूपाः अग्नयः एते तु सम्पादिताः वर्तन्ते। सम्पादितः नाम कोऽर्थः? एते तावत् मनश्चिदादयः सम्पाद्यन्ते। मनश्चित् इति किञ्चिदस्ति वा? चित् नाम चयनम्। मनः चयनं कथं भवति अर्हति? चयनं नाम अग्न्याधारः। मनः अग्न्याधारः भवति वा? न भवति। एवञ्च मनश्चिदादयः सम्पादिताः अग्नयः, वस्तुतः अग्नयः न भवन्ति। साम्पादिकत्वेन विद्यारूपः, यतः एते सम्पादिताः अत एव विद्यारूपाः, वैज्ञानिकाः, न वस्तुतः अग्न्याधारः। एतेषां क्रियामयकृत्वनुप्रवेशेन क्रियारूपत्वं वा विद्यामयकृत्वनुप्रवेशेन विद्यारूपत्वं वा इति संशयः। पूर्वपक्षे वदति क्रियारूपत्वमेव इति। पूर्वाधिकरणे प्रकरणात् वाक्यस्य बलीयस्त्वम् उक्तम्। अस्मिन् अधिकरणे प्रकरणस्य दौर्बल्ये किं प्रमाणं नास्ति? प्रकरणस्य स्वीकारः कर्तव्यः एव। प्रकरणस्य त्यागे किमपि प्रमाणं नास्ति इति कृत्वा अस्मिन् अधिकरणे प्रकरणस्य सङ्ग्रहः कार्यः इत्युच्यते। पूर्वविकल्पः इत्यादिना चित्त्याग्नित्वेन सम्पादितानां येषां मनश्चिदादीनां क्रत्वनुप्रवेशसाकाङ्क्षाणां स्वदेशे कृतविध्यभावात्
पूर्वत्र असद्वा इदमग्रासीत् इत्यादिना इष्टकचितस्याग्नेः प्रकृतत्वादि तत्र वदति पूर्वविकल्पः तत्र चित्याग्निः इति एते तु चित्याग्नयः न सन्ति मनश्चिदादयः चित्याग्नित्वेन सम्पादिताः एते येषाम् मनश्चिदादीनाम् तत्र यतः चित्याग्नित्वेन सम्पादितत्वम् अतः कृत्वनुप्रवेशसाकाङ्क्षत्वमस्ति कश्चित् राजत्वेन तत्र नियमितश्चेत् सः राज्यम् आकाङ्क्षति राजत्वेन अभिषिक्तश्चेत् किं करोति अनन्तरं मम राज्यं किमिति पृच्छति चित्याग्नित्वेन सम्पादिताः एते मनश्चिदादयः कृत्वनुप्रवेशसाकाङ्क्षाः भवन्ति तत्र स्वदेशे क्रतुः कोऽपि नास्ति अत्र शतपथं ब्राह्मणे यत्र पठनमस्ति तत्र क्रतुः नास्ति तर्हि असद्वा इदमग्र आसीत् इत्यादिना इष्टकचितस्य अग्नेः प्रकृतत्वात् पूर्वत्र असद्वा इदमग्र आसीत् इत्यादिना इष्टकचितस्य अग्नेः प्रकृतत्वात् इति तत्र इष्टकचितः अग्निः पूर्वं प्रकृतः तस्य च क्रियामयक्रतु अव्यभिचारित्वेन तत्र क्रतुसन्निधानात् तत्प्रकरणगृहीता मनश्चिदादयः तेन इष्टकचितेन अग्निना विकल्प्यमानाः क्रियारूपाः एव स्युः अत्र शतपथब्राह्मणे एव असद्वा इदमग्र आसीदिति पूर्वत्र उक्तमस्ति तैत्रीय आरण्यके असद्वा इदमग्र आसीदिति यदुक्तं तदत्र न स्वीकर्तव्यम् असद्वा इदमग्र आसीदिति उक्त्वा इष्टकचितः अग्निः पूर्वं प्रकृतः इष्टकचितः अग्निः नाम इष्टकया सम्पादितः अग्निः तत्र मनश्चितः नाम मनः चीयते इति मनश्चित् इष्टकचितः तत्र अत्र चित् शब्दः नास्ति इष्टकया चितम् इत्यर्थः तत्र दकारान्तः चित् शब्दः तत्र नास्ति चितम् इति शब्दः चयनविशिष्टम् इति अर्थे इष्टकया चितः यः अग्निः स्थण्डिलः सः स्थण्डिलः पूर्वं प्रकृतः स तु क्रियामयक्रतु अव्यभिचारी इष्टकया किल चयनं क्रियते चयनम् इति क्रियते इष्टकया किल चयननिर्माणं क्रियते इष्टकचितः यः अग्निः सः क्रियामयक्रतु अव्यभिचारी सः पूर्वप्रकृतः तत्र क्रतुसन्निधानं वर्तते तत्प्रकरणगृहीताः मनश्चिदादयः अपि इष्टकचितेन अग्निना विकल्प्यमानाः क्रियारूपा एव स्युः पूर्वम् इष्टकचितः अग्निः उक्तः सः इष्टकचितः अग्निः क्रतु अव्यभिचारी यत्र यत्र इष्टकचितः अग्निः खण्डिलः वर्तते तत्र अवश्यं क्रतुः भवति सः पूर्वं प्रकृतः तत्प्रकरणे मनश्चिदादयः पठिताः एतेषामपि प्रकरणपठितानां क्रियामयकृत्वनुप्रवेशः एव कर्तव्यः परन्तु एते विद्यारूपा किल इत्येत् क्रियामयकृत्वनुप्रवेशः भवितुमर्हति मानसवत् इति मानसग्रहः इति एकः ग्रहः द्वादशाहम् इति किञ्चित् कर्म प्रसिद्धम् तत्र अविवाक्यम् इत्युक्तम् तत्र द्वादशाहे अविवाक्ये इत्यत्र पाठभेदः श्रुतप्रकाशिकायां दृश्यते विवाक्ये विगतवाक्ये यद्वा अविवाक्ये विविधवाक्यरहिते इति अत्र भावप्रकाशिकायां तत्र विवाक्यम् इति वा
अविवाक्यम इति वा तत् संज्ञा नास्ति, संज्ञा नास्ति द्वादशाहम् इति कर्म, तत्र दशमे अहने मानसग्रहः वर्तते, सः मनसा निष्पाद्य ग्रहः, मनसा निष्पाद्य मनोनिष्पाद्यं यद् ग्रहणम् आसादनं स्तोत्रं शस्त्रं प्रत्याहरणं भक्षणम् एतत् सर्वं मानसग्रहे अन्तर्भूतम्। ग्रहः चेत् तत्र ग्रहणं कर्तव्यं किल, ग्रहणं पात्रविशेषः, काष्ठपात्रविशेषः, तत्र ग्रहणं कर्तव्यम्। अनन्तरम् आसादनं कर्तव्यम्, अनन्तरं स्तोत्रं कर्तव्यम्। सर्वस्यापि ग्रहस्य स्तोत्रमस्ति, ग्रहणानन्तरं स्तोत्रम्, तत्र ग्रहणानन्तरं स्तोत्रं शास्त्रं प्रत्याहरणं पुनः आनयनं भक्षणम् एतत् सर्वं भवति किल, एतत् सर्वं मनसैव कर्तव्यम्। वस्तुतः किमपि नास्ति चेत् मनोनिष्पाद्य ग्रहण आसादन स्तोत्रशस्त्र प्रत्याहरण भक्षण विशिष्टः मानसग्रहः, सः विद्यारूपः एव, परन्तु क्रियामयकृत्वं गत्वं तत्र स्वीकृतं किल तस्य, तद्वत् अत्रापि क्रियावयकर्तुं प्रवेशः भवितुमर्हति इत्युक्तं पूर्वविकल्पः प्रकरणस्य क्रियामानसवत् पूर्वेण इष्टकच्चित्तादिना विकल्पः मनश्चिदादीनां विकल्पः भवति प्रकरणात्, प्रकरणात् स्यात्, प्रकरणात् विकल्पः प्रकरणात् स्यात्, अतः ते मनश्चिदादयः क्रियाः भवन्ति। क्रिया मानसवती अस्ति किल, क्रिया इति एकवचनं नास्ति, क्रियाः भवन्ति मानसवत्, क्रिया नाम क्रियारूपाः भवन्ति, क्रियामयकृत्वनुप्रवेशेन क्रियारूपाः भवन्ति मानसवत्, मानसग्रहः स्वयं विद्यारूपः सन्न क्रियामयकृत्वनुप्रवेशेन यथा क्रियारूपः भवति तथा इत्यर्थः। ज्ञातं वा? अतिदेशाच्च, तत्र अतिदेशादपि इष्टकचितेन अतिना मनश्चिदादीनां विकल्पः क्रियाः, क्रियामयकृत्वनुप्रवेशेन क्रियारूपाः इत्युक्ते किल, क्रियामयत्वञ्च क्रियारूपत्वञ्च अवगम्यते। तेषाम् एकैके एव तावान् यावान् असौ पूर्वः इति, तेषाम् एकैक एव तावान् यावान् असौ पूर्वः इति, तेषाम् एकैक एव तावान् यावान् असौ पूर्वः इति अधिदेशकृतः। पूर्वस्य इष्टकचितस्य अग्नेः वीर्यं मनश्चिदादिषु अधिदिश्यते, तेषां मनश्चिदादीनां मध्ये एकैकेव तावान् यावानसौ पूर्वः इष्टकचितः, तुल्यकार्यकारित्वं लब्धम्। तुल्यकार्यकारित्वात् विकल्पः, तदश्च इष्टकच्चिदवत् क्रतु निर्वर्तनेन रङ्गभूताः मनश्चिदादय कृत् क्रियामयकृत्वं प्रवेशेन क्रियारूपा एव इति। एवं प्राप्ते प्रचक्ष्महे क्रियामयकृत्वनुप्रवेशेन क्रियारूपत्वं पूर्वक्षितम्। विद्यैव तु निर्धारणाद्दर्शनाच्च तु शब्दः पक्षव्यावर्तकः। यदुक्तं मनश्चिदादयः क्रियामयकृत्वनुप्रवेशेन क्रियारूपा एव इत्युक्तं किल, तथा नास्ति। विद्यारूपा एव एते विद्यारूपकृत्वन्वयिनः इत्यर्थः। विद्यारूपा एव एते विद्यारूपा एव भवन्ति। विद्यारूपकृत्वन्वयिनः विद्यारूपा एव एते विद्यारूपक्रतु अन्वयिनः भवन्ति, अन्वयिनः भवन्ति इति। विद्यारूपा एव एते विद्यामयक्रतु अन्वयिनः भवन्ति इति कुतः?
निर्धारणात् दर्शनाच्च निर्धारणम् दर्शनम् च वर्तते। निर्धारणम् एवं वर्तते ते हैते विद्याचित एव विद्या हैवत् येते एवं विदश्चिता भवन्ति। अत्र निर्धारणम् इति वाङ् मनश्चक्षुरादि व्यापाराणाम् इष्टकादिवत् चयन अनुपत्तेः मानस मनसा संपादित अग्नित्वेन विद्यारूपत्वे सिद्धेपि विद्याचित एव विद्यया हैव एते इति च अवधारणम् विद्यामयकृत्वन्वयेन विद्यारूपत्व ज्ञापनार्थमिति निश्चीयते इति। तत्र निर्धारणात् दर्शनाच्च इति अस्ति। निर्धारणम् नाम निश्चयकरणम्। कथम्? तत्र ते हैते विद्याचित एव इत्युक्तम्। विद्याचित एव इत्युक्ते एते मनश्चिदादयः विद्याचित एव इति कथितम्। अयम् विद्याचित एव इति निर्धारणम् कुतः कृतम्? माङ् मनः चक्षुरादिव्यापाराः सन्ति किल, एते व्यापाराः इष्टकादिवत् चयन अनुपत्तेः तत्र एतेषाम् व्यापाराणाम् इष्टकादिवत् चयन अनुपत्तेः इष्टकाया यथा चयनम् क्रियते तद्वत् एतेषाम् व्यापाराणाम् चयनम् तु न भवति इति कृत्वा एते व्यापाराः मनसा सम्पादित अग्नित्वेन विद्यारूपत्वे सिद्धेऽपि विद्यारूपत्वम् सिद्धम् चेदपि विद्याच्च एव विद्यया हैव एते इति अवधारणम् तत्र निर्धारणम् वर्तते। विद्याचित एव विद्ययाः एव एते इति अवधारणम् वर्तते। तत्र मनसा सम्पादित अग्नित्वेन विद्यारूपत्वे सिद्धेऽपि विद्यारूपत्वम् सिद्धम् चेदपि केषाम्? वाङ् मनश्चक्षुरादिव्यापाराणाम् व्यापाराणाम् इष्टकादिवत् चयन अनुपत्तेः इष्टकादिना यत् चयनम् भवति तद्वत् एतेषाम् व्यापाराणाम् इष्टकादिवत् चयनम् न सम्भवति। एतेषाम् व्यापाराणाम् मनसा सम्पादित अग्नित्वमेव वर्तते। अत्र मनश्चितः इत्यत्र मनः चयनमिति नार्थः, मनोव्यापारः चयनमित्यर्थः। विद्यारूपत्वम् कथम् भवति? मनसः कस्यचित् द्रव्यस्य चक्षुषः कस्यचित् द्रव्यविशेषस्य अग्नित्वम् अत्र नोच्यते, तद्व्यापारस्य अग्नित्वम् उच्यते। तेषाम् व्यापाराणाम् इष्टकादिना यत् चयनम् भवति तद्वत् चयनत्वम् नास्ति। एवं च अग्नित्वेन विद्यारूपत्वे सिद्धेऽपि इति अपि शब्देन किम् उच्यते? विद्यारूपत्वम् सिद्धम् चेदपि विद्यया विद्याचित एव एते ते तु विद्यारूपा एव तथापि विद्याचित एव इति कथनेन तस्य विद्यारूपत्वे सिद्धेऽपि तेन अभिशब्देन किम् उच्यते? विद्यारूपत्वांशः भवति चेदपि क्रियामयकर्त्वनुप्रवेशः नास्ति इत्युच्यते। विद्यारूपत्वम् सिद्धम् चेदपि मानसग्रहादिवत् क्रियामयकृत्वनुप्रवेशः नास्ति विद्याचित एव इत्यनेन तत्रैव परिवसानम् भवति अभिशब्दस्य स्वारस्यम्। विद्यारूपत्वेऽपि इत्यनेन मानसग्रहादिवत् विद्यारूपत्वे सिद्धेऽपि मानसग्रहादिवत् क्रियामयकृत्वनुप्रवेशेन क्रियारूपत्वम् नास्ति। दृश्यते च अत्रैव येषाम् शेषी विद्यारूपकृतुः दर्शनाच्च इत्यस्य व्याख्यानम्। विद्यारूपः क्रतुः
शेषी अंगी अत्रैव लभ्यते अत्रैव लभ्यते तरी क्रियामय कृत्वनु प्रवेशः इति कुतः उच्यते ते मनसैव आधीयन्त मनसैव आचीयन्त मनसा येषु ग्रहाः अगृह्यन्त मनसा अस्तुवन्त मनसा अशंसन् तत्र ते मनसैव अधीयन्त इति उक्तौ मनसैव ज्ञाताः भवन्ति मनसैव पठिताः इत्यर्थे स्यात् मनसैव पठिताः मनसैव अचीयन्त मनसैव चयनं कृतं मनसैव येषु ग्रहाः अगृह्यन्त मनसा एव येषु ग्रहाः अगृह्यन्त नाम ग्रहणं कृतम् इत्यर्थः तत्र ग्रहशब्दस्य ग्रहशब्दस्य पात्रमिति नार्थः ग्रहणानि कृतानि मनसा अस्तुवन्त मनसैव स्तोत्रं कृतं मनसा अशंसन मनसैव शस्त्रं कृतं यत्किञ्च यज्ञे कर्म क्रियते यत्किञ्च यज्ञीयं कर्म मनसैव तेषु मनोमयेषु मनश्चित्सु मनोमयम् अक्रियत मनोमयेषु मनश्चित्सु मनोमयम् अक्रियत इति अनेन किं ज्ञायते अस्य विद्यामयः यः क्रतुः विद्यामयः यः क्रतुः स एव तत्र मनश्चिदादीनां शेषी इति लभ्यते मनोमयेषु मनश्चित्सु मनोमयम् अक्रियत इत्युक्तं किल सर्वम् एतत् सम्बन्धि मनोमयमेव इष्टगचितेषु अग्निषु यत् क्रियामयं यज्ञीयं कर्म क्रियते तत् मनोनिर्वर्त्येषु मनश्चिदाद्यग्निषु मनोमयमेव अक्रियत इति अर्थः तस्य इष्टगचितेषु अग्निषु यत् क्रियामयं यज्ञीयं कर्म क्रियते यत्किञ्च यज्ञीयं कर्म यज्ञसम्बन्धिकर्म यत्किञ्चित् इष्टकचितेषु अग्निषु क्रियते अत्र मनसैव क्रियते इति कथनेन मनोनिर्वर्त्येषु मनश्चिदाद्यग्निषु मनोमयमेव अक्रियत इष्टकचितेषु अग्निषु यत् कार्यं कर्तव्यं तत् मनोमयेषु मनश्चिदाद्यग्निषु तत्कर्म कृतम् नाम लौकिके अग्नौ यत् कर्तव्यं तत् बौद्धिके अग्नौ कृतम् इत्यर्थः तत् मनोनिर्वर्त्येषु मनसा निर्मीयमाणेषु मनश्चितादि अग्निषु मनोमयमेव अक्रियत वस्तुतः मनसा अनुसन्धानं कृतम् इत्यर्थः वस्तुतः न कृतम् इत्यर्थः अतः क्रतुरपि विद्यामय एव अत्र प्रतीयते यज्ञसम्बन्धी इति उक्त्वा तत्र मनोमयमेव कृतम् इत्युक्तौ नन्वत्र विधिपद आश्रवणात् फलसम्बन्ध अप्रतीतेः इष्टकचित अग्न्युपस्थापित क्रियामयकृतु प्रकरणात् विद्यामयकृत्वेन विद्यारूपता येषां बाध्येत इति तत्र उच्यते अत्र विधिपदं किमपि नास्ति विधिपदं नास्ति फलसम्बन्धः न प्रतीयते फलसम्बन्धोऽपि न प्रतीयते विधिपदमपि न श्रूयते तर्हि इष्टकचित अग्निः अस्ति किल तदुपस्थापितः यः क्रियामयकृतु तदुपस्थापितं क्रियामयकृतु प्रकरणम् इष्टकचित अग्निना क्रियामयकृतु प्रकरणम् उपस्थापितम् इदं प्रकरणं तु क्रियामयकृतु प्रकरणमेव तत् तस्मात् प्रकरणात् विद्यामयकृत्वन्वयेन विद्यारूपता येषां बाध्येत कोऽर्था इति चेत् क्रियामयकृतु प्रकरणं वर्तते क्रियामयकृतु प्रकरणं तावत् इष्टकचित अग्निना उपस्थापितं वर्तते विद्यामयकृतुः इति भवता उच्यते अत्र विधिपदं किमपि न श्रूयते फलसम्बन्धोऽपि न श्रूयते अतः किं भवति अफलत्वे सति अस्य पृथक्त्वं न भवति किल विद्यामय विद्यारूपता कथं वक्तुं विद्यामयकृत्वनुप्रवेशेन विद्यारूपता कथं वक्तुं शक्यते इति चेत् श्रुत्यादि बलीयस्त्वाच्चन बाधः श्रुतिलिङ्गवाक्यानां प्रकरणात् बलीयस्त्वम् उच्यते प्रकरणात् विद्यामयकृत्वनुप्रवेशः भवता उच्यते श्रुत्यादिना मया विद्यामयकृत्वनुप्रवेशः उच्यते
श्रुत्यादि अवगतः कृतु येषां ततन्वयश्च दुर्बलेन प्रकरणेन बाधितुं न शक्यते। श्रुति कुत्र अस्ति? ते हैते विद्याचित एव, ते येते विद्याचित एव इति श्रुति वर्तते। ताम विवृणोति, ताम श्रुतिं विवृणोति विद्यया हैव येते एवं विदः चिताः भवन्ति। विद्यया हैव येते एवं विदः चिताः भवन्ति इति। विद्यया विद्यामयेन कृतुना संबद्धाः मनश्चिदादयः चिताः भवन्ति इत्यर्थः। विद्यया हैव येते, विद्या हैव येते एवं विदः चिताः भवन्ति इत्यनेन ते हैते विद्याचित एव इति वाक्यम् उपोद्बलितं वर्तते। विद्यया विद्यामयेन कृतुना संबद्धा मनश्चिदादयः चिता भवन्ति, तान् हेतान् एवं विदे सर्वदा सर्वाणि भूतानि चिन्वन्त्यपि स्वपते इति लिङ्गम् श्रुतिः उक्ता, लिङ्गम् उच्यते। तान् ह एतान् एवं विदे सर्वदा सर्वाणि भूतानि चिन्वन्त्यपि स्वपते, लिङ्गत्वं कथम् इति चेत् सर्वदा सर्वाणि भूतानि चिन्वन्ति अपि चिन्वन्त्यपि स्वपते। तेन किं भवति? यः एवं विद्यानिष्ठः भवति तस्मै सर्वाणि भूतानि सर्वदा चिन्वन्त्यपि चिन्वन्त्यपि स्वपते। नाम चयनरूपाणि सन्ति, चयनरूपाण्यपि सन्ति स्वपते इत्यस्ति। तस्य अस्य अर्थः लिखितः वर्तते वाक्यञ्च एवं विदे चिन्वन्ति इति। समभिव्याहारो वाक्यम् एवं विदे विद्यामयकृतुमते सर्वाणि भूतानि सर्वदा विचिन्वन्ति, सर्वभूतकर्तृकं सर्वकालव्यापी चयनम् एवं विदे एवं विद्यानिष्ठाय सर्वदा सर्वाणि भूतानि चयनं कुर्वन्ति इति कथनेन कथनेन लिङ्गं ज्ञायते, लिङ्गं ज्ञायते किल। वाक्यमपि इदमेव, वाक्यमपि अत्र वर्तते एवं विदे चिन्वन्ति इति वाक्यमपि भवति। कथम्? एवं विदे विद्यामयकृतुमते सर्वदा सर्वाणि भूतानि विचिन्वन्ति इत्यर्थः। सर्वभूतकर्तृकं सर्वकालव्यापी यत् चयनं मनसा सम्पादितं परिमितकर्तृकालक्रियामय इष्टकचितकार्यद्वारेण कृत्वनुप्रवेशसम्भवम् अलभमानम् विद्यामयकृत्वनुप्रवेशे लिङ्गं भवति। लिङ्गं लिखितं पश्यन्तु, तत्र किं भवति? सर्वभूतकर्तृकं सर्वकालव्यापी चयनम् अत्र उक्तम्। इदं मनसा सम्पादितं वर्तते। क्रियामयकृत्वनुप्रवेशः उच्यते चेत् परिमितकर्तृ परिमितकर्तृ परिमितकाल परिमितकर्तृक परिमितकालकक्रिया तादृशक्रियामय क्रियामय क्रियामयः इष्टकचित क्रियामयम् इष्टकचितकार्यम् इष्टकचितकार्यम् तद्वारेण कृत्वनुप्रवेशः कथं वक्तुं शक्यते? इष्टकचितकार्यम् इष्टकचितेन यत् कार्यं भवति, यत् कार्यं भवति तत् कार्यं कथं भवति? परिमितकर्तृ काल क्रियामय इष्टकचितम्। इदम् इष्टकचितम् परिमितकर्तृकालक्रियामयम्। तादृश इष्टकचितस्य यत् इष्टकचितम् कार्यम् इष्टकचितम् यत् कार्यम् तद्वारेण कर्त्वनुप्रवेशः सर्वभूतकर्तृक सर्वकालव्यापि चयनस्य कथं भवितुमर्हति?
सर्वभूतकर्तृक सर्वकालव्यापी यत् चयनं वर्तते तस्य चयनस्य परिमितकर्तृकालक इष्टकचित कार्यद्वारेण क्रियामयकर्तृत्वन प्रवेश कथं कर्तुं शक्यते अतः विद्यामयकर्तृत्वन प्रवेश वक्तुं शक्यते इत्यर्थः तत्र उक्तं विधिप्रत्ययः न श्रूयते किल फलसम्बन्धः न प्रतीयते किल तदा क्रियामयक्रतोः अन्यश्च विद्यामयक्रतुः न संभवति इति विधिप्रत्ययः न श्रूयते फलसम्बन्धश्च न प्रतीयते अतः विद्यामय क्रियामयक्रतोः अन्यः विद्यामयक्रतुः न भवितुम् अर्हति शेषि इति पृष्टम् तत्र वदति अनुबन्धादिभ्यः प्रज्ञान्तर पृथक्त्ववत् दृष्टश्च तदुक्तम् इति इष्टकचित अन्वयिनः क्रियामयात् क्रतोः विद्यामयोऽयं क्रतुः पृथक्त्वेन अनुबन्धादिभ्यः पृथक्त्वहेतुभ्यः अवगम्यते कोऽर्थः इति चेत् इष्टकचित अन्वयि इष्टकचित अन्वयि क्रियामयः क्रतुः विद्यामयः क्रतुः पृथक्त्वेन अवगम्यते कथम् अनुबन्धादिभ्यः पृथक्त्वहेतुभ्यः अनुबन्धादिभ्यः पृथक्त्वहेतुभ्यः विद्यामयोऽयं क्रतुः क्रियामयक्रतोः भिन्नत्वेन अवगम्यते अनुबन्धाः के यज्ञानुबन्धिनः ग्रहस्तोत्रशस्त्रादयः मनसा येषु ग्रहा अगृह्यन्त मनसा अस्तुवन्त मनसा अशंसन् इति यज्ञानुबन्धिनः एवम् अनुबन्धादिभ्यः आदिशब्देन श्रुत्यादयः श्रुतिलिङ्गवाक्यानि पूर्वोक्तानि किल अनुबन्धादिभ्यः तत्र ग्रहस्तोत्रशस्त्रादि शस्त्राद्यनुबन्धः ग्रहस्तोत्रशस्त्राद्यनुबन्धः श्रुत्यादयः तेभ्यः पृथक्त्वहेतुभ्यः पृथक्त्वहेतुभ्यः अयं पृथक् इति ज्ञायते प्रज्ञान्तरपृथक्त्ववत् इत्युक्तम् अनुबन्धादिभ्यः पृथक् अवगम्यते कथं प्रज्ञान्तर पृथक्त्ववत् इति तत्र दहनविद्यादि यथा दहनविद्यादि क्रियामयात् क्रतो पृथग्भूतं श्रुत्यादिभिः अवगम्यते तथा अयमपि प्रज्ञान्तरं विद्यान्तरं दहनविद्यादिकं दहनविद्या दर्शपूर्णमास इष्टितः भिन्ना वा न वा कथं भिन्ना श्रुत्यादिभिः पृथग्भूतं श्रुत्यादिभिः अवगम्यते एवम् एवम् अयमपि एवम् अनुबन्धादिभिः पृथग्भूते विद्यामये यज्ञे अवगते सति विधिः परिकल्प्यते प्रज्ञान्तरपृथक्त्ववत् एवं पृथक्त्वे ज्ञमते सति विधिपरिकल्पनम् अस्माभिः क्रियते विधिः नास्ति इति भवता उक्तम् विधिः नास्ति भवता उक्तम् विधिः अस्ति इति भवता अस्माभिरुच्यते अनुवादस्वरूपेषु कल्प्यमानो विधिः तदुक्तम् वचनानि तु अपूर्वत्वादिति पूर्णमीमांसासूत्रम् वचनानि तु अपूर्वत्ता इति सूत्रम् पूर्वमपि आगतमस्ति अनुवादस्वरूपम् वाक्यम् भवति चेदपि तत्र अनुवादस्वरूपम् वाक्यम् अस्ति चेदपि अस्माभिः परिकल्प्यते अनुवादस्वरूपम् वाक्यम् अस्ति चेदपि तत्र अपूर्वम् भवति चेत् तत्र शेषभक्षणाधिकरणम् इति अधिकरणम् वर्तते सोमे अवचनात् भक्षो न विद्यते इति सोमे अवचनात् भक्षो न विद्यते इति पूर्वपक्षः प्रैतु होतुश्चमसः प्रोद्गातृणाम् इति होतृचमस उद्गातृचमसादिसमाख्यादर्शनात्
चमसपदस्य भक्षणपात्रवाचित्वात् होत्रादिभक्षः वेद्यते सोमचमसा इति लौकिक समाख्यया च वषट्कर्तुः प्रथमभक्षः सदसि भक्षयन्ति इत्यादि वाक्यान्तराण्यपि सन्ति तेषां विधायकत्वरूपवचनत्वाभावेऽपि तथात्वं येषितव्यम् इति अत्र अयम् आशयः सोमे अवचनात् भक्षो न विद्यते सोम भक्षणं क्रियते किल वचनं नास्ति इति पूर्वपक्षः तत्र वदति प्रयितु होतु चमसः प्रयितु होतुश्चमसः प्र उद्गातृणाम् होतुः चमसः प्रोद्गातृणाम् इति तत्र होतृचमसः उद्गातृचमसः इति समाख्या वर्तते चमसशब्दः भक्षणपात्रवाचि होतृचमसः इति भक्षणपात्रवाचि शब्दः वर्तते चेत् भक्षणं कुतः न भवेत् इति सोमचमसः इति लौकिकसमाख्या वर्तते वषट्कर्तुः प्रथमभक्षः इत्यस्ति यदि भक्षणमेव नास्ति वषट्कर्तुः प्रथमभक्षः इति कथं भवितुमर्हति प्रत्यञ्च परेत्य सदसि भक्षयन्ति इति वाक्यमस्ति अनुवादस्वरूपेष्वपि वाक्येषु विधिः कल्पनीयः इति अत्र उक्तमस्ति पूर्व्यां सहायां तत्र तृतीयाध्याये द्वितीयपादे षष्ठम् षष्ठम् अधिकरणमिदम् फलसम्बन्धः नास्ति इति भवता उक्तम् तत्र वदति तेषाम् एकैक एव तावान् यावानसौ पूर्वः इति अधिदेशकृतः किल तेन स्वक्रतुद्वारेण इष्टकचितस्य अग्नेः यत् फलम् तदेव फलम् मनस्थितादीनापि स्वक्रतुद्वारेण विद्यामयक्रतुद्वारेण फलमिति अवगम्यते ज्ञातं वा अतिदेशेन तुल्यकार्यकारित्वम् अवगम्यते अतः विद्यामयकृत्वनप्रवेशः नास्ति क्रियामयकृत्वनप्रवेशः एव अवगम्यते इति यदुक्तम् तत्र वदति न सामान्यादपि उपलब्धे न सामान्यादपि उपलब्धे मृत्युवन्न हि लोकापत्तिः इति न सामान्यादपि उपलब्धेः तत्र अतिदेशस्थले अवान्तरव्यापारः अपि तुल्यः भवेदिति न निर्बन्धः न सामान्यादपि तत्र अवान्तरव्यापारोऽपि तुल्यः भवेदिति निर्बन्धः येन क्रियामयकर्त्वनुप्रवेशः येषां स्यात् यस्मात् कस्माच्चित् सामान्यमात्रात् अधिदेशोपलब्धे न इति तु एकं पदम् न अवान्तरव्यापारस्यापि तुल्यतया भवितव्यम् इति निर्बन्धः नास्ति सामान्यादपि उपलब्धे यस्मात् कस्माच्चित् समानधर्मादपि अतिदेशः उपलभ्यते कुत्र उपलभ्यते एष एव मृत्युः एष एतस्मिन् मण्डले पुरुषः इति संहर्तृत्वसामान्यमात्रात् मृत्युतुल्यत्वम् उच्यते संहर्तृत्वं सामान्यधर्मः संहर्तृत्वसामान्यधर्ममात्रमाश्रित्य मृत्युतुल्यत्वम् उच्यते एष एव मृत्युः स एष एव मृत्युः एष एतस्मिन् मण्डले पुरुषः इत्युच्यते न हि तत्र मण्डलपुरुषस्य मृत्युवत् तल्लोकापत्तिः मण्डलपुरुषस्य मृत्युवत् तल्लोकापत्तिः नास्ति नाम मण्डलपुरुषस्तु मण्डले किल वर्तते मृत्युलोके नास्ति तद्देशप्राप्तिरपि नास्ति इति एवम् इहापि मनश्चितादीनाम् इष्टकचित अग्निवत् भाव अतिदेशः
क्रियते इति इति मात्रेण इष्टकचित अग्नि देश रूप क्रियामय कृत्व अनुप्रवेशेन अपि न भवितव्यम्। इष्टकचित अग्नेः यो देशः यः अंगी क्रियामय क्रतुः तदनुप्रवेशः अत्रापि वक्तव्यः इति नास्ति। देश शब्दस्य अंगी इति व्याख्यानं कृतम्। इष्टकचित अग्नेः यः अंगी सः अस्यापि अंगी इति न वक्तव्यम्। अंगी क्रियामय क्रतुः तदनुप्रवेशः मनश्चिदादीनापि वक्तव्यः इति नास्ति न इति एकं वाक्यं। सामान्यादपि उपलब्धेः सामान्यादपि सामान्यमात्रेणापि उपलब्धेः मृत्युवत् तन् मृत्युवत् नहि मृत्युवत् तल्लोकापत्तिः आदित्यमण्डले वर्तमानस्य पुरुषस्य मृत्युवत् नहि लोकापत्तिः हि यतः मृत्युवत् लोकापत्तिर्नास्ति लोकापत्तिर्नास्ति यतः इत्यपि वक्तुं शक्यते। नास्ति किल इत्यपि प्रसिद्ध्यर्थकः हि शब्दापि वक्तुं शक्यते। तत्र सामान्यादपि उपलब्धे इत्यस्य विवरणं करोति। मृत्युवत् लोकापत्तिर्नास्ति किल मृत्योः यथा लोकापत्तिर्नास्ति लोकापत्तिर्नास्ति इति प्रसिद्धिं प्रदर्शयति। न इत्यत्र मृत्युवत् इति दृष्टान्तः लोकापत्यं मृत्युः यथा मृत्युवत् तल्लोकापत्तिः मृत्योः मृत्युवत् तल्लोका मृत्युवत् लोकापत्तिर्नास्ति इत्येव मृत्युवत् लोकापत्तिर्नास्ति इति प्रसिद्धिं द्योतयति। परेण च शब्दस्य ताद्विध्यं भूयस्त्वा तुरबन्धः इति सूत्रम्। परेण ब्राह्मणेन अस्यापि मनश्चिदाद्यभिधायिनः शब्दस्य ताद्विध्यं विद्याप्रतिपादकत्वम् अवगम्यते इति। परं ब्राह्मणं किम् अयं वावलोकः एषोऽग्निश्चितः इत्यस्ति। एषोऽग्निश्चितः इति अग्निश्चितः इति न एषोऽग्निश्चितः तस्य आप एव परिश्रिताः इति। तत्र किम् उक्तम् इति चेत् अग्नौ भूम्यन्तरिक्षादि भावनाः तत्र उक्ताः। अयमाशयः अग्निर्नाम इष्टकाभिः सम्पादितः स्थण्डिलविशेषः। तत्र लोकं प्रणा इति शब्दः छिद्रं प्रणा इति शब्दवत् पूरक इष्टकाविशेषपरः वर्तते। लोकं प्रणच्छिद्रं प्रणा इति मन्त्रः किमर्थं भवति इति चेत् इष्टकाः तत्र स्थाप्यन्ते। तत्र कासुचित् इष्टकासु लोकं प्रणत्वम् अस्ति। कासुचित् इष्टकासु छिद्रं प्रणात्वं वर्तते। पूर्णं कर्तव्यं किल चयनकाले इति। तत्र ताः इष्टकाः उपासनीयाः भवन्ति। तासु इष्टकासु उपासनं विधीयते। कासुचित् इष्टकासु लोकं प्रणात्वं छिद्रं प्रणात्वं वर्तते। तत्र लोकं प्रणाः इति याः इष्टकाः ताः इष्टकाः उपास्याः। कथम् उपास्याः इति चेत् इष्टकानां भूमित्वेन अन्तरिक्षत्वेन एवम् अन्यान्यरूपेण उपासनं कर्तव्यम् इति विहितम्। ज्ञातं वा? उपासनं यदा क्रियते भूमित्वेन उपासनं यदा क्रियते तदानीं परिश्रणं
परिषेचन जलम अस्ति किल तत्र परिषेचनम क्रियते किल परिषेचन जले समुद्र दृष्टि ही कर्तव्य तदेव तत्र उक्तमस्ति तस्य आपः एव परिश्रुता इति तत्र समुद्र दृष्टि ही कर्तव्य परिषेचन जले स्थंडिलं परिषिञ्चति इति अस्ति किल परिषेचन जले समुद्र दृष्टि कर्तव्य तत्र फलम उक्तम सयोहित देवं वेद लोकं प्रणा येनं भूतं एतत् सर्वं अभिसंपद्यते इति पाठः सयोह एतद् एवं वेद लोकं प्रणा यः लोकं प्रणाम एवं वेद नाम इष्टकाम एवं वेद नाम भूत्वेन वेद भूमित्वादिना वेद भूमित्वेन वेद एनं भूतं एतत् एवं वर्तमानं तं पुरुषं सर्वं अभिसंपद्यते तत्र सर्वं अभिसंपद्यते सर्वे प्राणिनः शेषभूताः भवन्ति इत्यर्थः ज्ञायते वा तत्र फलविशेषोऽपि उक्तः अग्रे अग्निरहस्ये एव वैश्वानरविद्यापि वर्तते अतः अग्निरहस्यं विद्यामात्रविषयकमिति वक्तुं न शक्यते एवं तर्हि विद्यामयाः मनश्चिदादयः बृहदारण्यके किल योजनीयाः किमर्थम् अत्र अनुबन्धाः इति चेत् तत्र उच्यते भूयस्त्वात्तु अनुबन्धः मनश्चिदादिषु सम्पादनीयानाम् अग्न्यङ्गानां भूयस्त्वात् इति तत्र मनश्चिदादीनां मनश्चिदादयः उक्ताः किल तत्र सम्पादनीयानि मनश्चिदादयः सन्ति तेषु अग्नि अङ्गानि बहूनि अत्र सम्पादनीयानि भवन्ति कानि इति चेत् मनश्चित् इत्युक्त्वा तावन्मात्रेण न तिष्ठति मनसेषु मनसा एषु ग्रहा गृह्यन्त मनसा अस्तुवन्त चयनं कृत्वा चयनस्य उपरि यद्यत् कर्तव्यं तद् बहु अत्र उक्तमस्ति तत्सर्वम् अत्र उक्तमिति कृत्वा अत्र पठितम् अग्निरहस्ये इदं सर्वं पठितम् इति एक आत्मनः शरीरे भावात् इति पूर्वपक्षसूत्रम् एके आत्मनः शरीरे भावात् इति पदच्छेदः पूर्वाधिकरणं प्रसङ्गादागतम् तत्पूर्वाधिकरणे प्रकरणस्य दुर्बलत्वम् उक्तम् पूर्वाधिकरणे प्रकरणस्य दुर्बलत्वम् किमर्थम् वक्तव्यमिति शङ्कायाम् अधिकरणस्य प्रवृत्तिः इदम् अधिकरणम् तत्पूर्वाधिकरणेन सम्बद्धम् सर्वासु विद्यासु भगवतः एव नारायणस्य उपास्यत्वम् उक्तम् तत्र प्रत्येकात्मापि अनुसन्धेयः इति सङ्गतिः तत्र पूर्वपक्षी वदति परविद्यासु उपास्य उपासनस्वरूपवत् उपासकस्वरूपस्यापि ज्ञातव्यत्वम् उक्तम् इदम् अधिकरणमपि सिद्धान्ते अत्यन्तम् उपयुक्तमेव तृतीयाध्याये चतुर्थाध्याये वर्तमानानि अधिकरणानि सर्वाण्यपि सिद्धान्ते अत्यन्तम् उपयुक्तानि यथा सिद्धान्तप्रमेयाणि अत्र सन्ति अत्र पूर्वपक्षी मन्यते प्रत्येकात्मनः अपि उपास्यत्वम् उक्तम् किल सः प्रत्येकात्मा कीदृशः उपास्यः इति चेत् वदति शरीरे यथा वर्तमानः वर्तते तथा उपास्य कोऽर्थः इति चेत् त्रयाणामेव चैव उपन्यासः प्रश्नश्च इति सूत्रम् तत्र उपेतृस्वरूपम् उपायस्वरूपम् प्राप्यस्वरूपम् इति त्रयाणामपि प्रश्नः कृतः उपन्यासः भवति इति तत्र त्रयाणामेव चैव उपन्यासः प्रश्नश्च इति सूत्रम् तत्र सूत्रे किम् उक्तम् आनुमानिकाधिकरणे
उपेतृस्वरूपमपि ज्ञातव्यम् इत्युक्तम्। आत्मेत् उपगच्छन्ति ग्राहयन्ति इति अग्रे तरुण सूत्रम् वर्तते। तत्र प्रत्यगात्मा परमात्मात्मकत्वेन अनुसन्धेयः इत्युक्तम्। अहम् ब्रह्मास्मि इत्येव अनुसन्धानम्। अहम् ब्रह्मास्मि इत्येव उपासकाः उपगच्छन्ति, उपासनम् कुर्वते इति सूत्रकारः वदति। अहम् ब्रह्मास्मि इति अनुसन्धानम् नाम कोऽर्थः? अहम् इति शब्दस्य आत्मा इत्यर्थः। मदात्मत्वेन ब्रह्मणा अनुसन्धानम् कर्तव्यम्, अत्यन्तभिन्नत्वेन ब्रह्मणा अनुसन्धानम् न कर्तव्यम्, अस्मदात्मत्वेन अनुसन्धानम् कर्तव्यम्। तदेव अत्र अन्यथा लिखितम्, प्रत्यगात्मनः परमात्मात्मकत्वेन अनुसन्धानम् इति। परमात्मात्मकत्वेन अनुसन्धानम्, तत्र प्रत्यगात्मात्मत्वेन परमात्मना अनुसन्धानम् कर्तव्यमित्येव आत्मेति उपगच्छन्ति इत्यस्य यथाश्रुतार्थः। आत्मेति आत्मत्वेन उपगच्छन्ति इत्येव अर्थः, परन्तु शरीरे शरीरे भावः अत्र अनुसन्धेयः इति। इदानीम् प्रश्नः, अयम् प्रत्यगात्मा ज्ञाता कर्ता भोक्ता इह अमुत्र सञ्चारक्षमः अनुसन्धेयः, उत प्रजापतिवाक्योदित अपहतपापत्वादिस्वरूपः इति। प्रत्यगात्मा अनुसन्धेयः किल? प्रत्यगात्मा अनुसन्धेयश्चेत् प्रत्यगात्मा कथम् अस्ति? ज्ञाता कर्ता भोक्ता इदानीम् वर्तते। ज्ञातृत्वेन कर्तृत्वेन भोक्तृत्वेन इह अमुत्र सञ्चारक्षमः, तदन्तर प्रतिपत्त्यधिकरणमपि ज्ञातव्यम्। इह अमुत्र सञ्चारक्षमः नाम तादृशाकारविशिष्टः यः ज्ञात यः आत्मा प्रत्यगात्मा अनुसन्धेयो वा प्रजापतिवाक्योक्तः अपहतपापत्वादिविशिष्ट अनुसन्धेयः। प्रजापतिवाक्योक्त अपहतपापत्वादिविशिष्टस्तु कर्मकृत ज्ञातृत्व कर्तृत्व इहामुत्र सञ्चारक्षमत्वादि विरहितः, ज्ञायते किल? तथा अनुसन्धेयः इति चेत् पूर्वपक्षी वदति ज्ञातृत्वाद्याकारमात्र इत्येके मन्यन्ते, एके ज्ञातृत्वाद्याकारमात्रः ज्ञातृत्वाद्याकार मात्र विशिष्टः ज्ञातृत्वाद्याकार मात्र विशिष्टः अनुसन्धेयः इति एके मन्यन्ते। कुतः? अस्य उपासकस्य आत्मनः शरीरे भावात्। अस्य उपासकस्य आत्मनः शरीरे भावात्। अस्य उपासकस्य आत्मनः शरीरे भावात्। आत्मनः शरीरे वर्तमानस्य आत्मनः अस्य उपासकस्य आत्मनः शरीरे भावात्। तादृशरूपस्यैव भावात्, शरीरे वर्तमानस्य यादृशम् रूपम् तादृशरूपमेव अनुसन्धेयम्। शरीरे वर्तमानः अहम् उपासकः, मम किम् रूपम् भवति? ज्ञातृत्वकर्तृत्व इहामुत्रसञ्चारक्षमत्वादि रूपम् किल भवति? तद्रूपमेव अनुसन्धेयम् इति। एवञ्च तावतैव अनुसन्धानेन तत्फलसिद्धि उपपत्तेः इति। नहि कर्मसु अधिकृतानां, तदेव स्वारस्यम्, कर्मसु अधिकृताः स्वर्गादिफलार्थिनः तेषाम् ज्ञातृत्वाद्यतिरेकेण फलानुभवदशायां यादृशम् रूपम् तादृशम् रूपम् साधनानुष्ठानदशायाम् अनुसन्धातव्यम्। पश्यन्तु कश्चित् दर्शपूर्णमासौ अनुतिष्ठति, सः किमर्थम् अनुतिष्ठति? स्वर्गार्थम् अनुतिष्ठति। स्वर्गः कदा भवति? दर्शपूर्णमास अनुष्ठानेन भवति। दर्शपूर्णमास अनुष्ठानेन स्वर्गो भवति इत्युच्यते किल? दर्शपूर्णमास अनुष्ठानेन स्वर्गो भवति नाम स्वर्गः कालान्तरभावी, इदम् शरीरम् तदानीम् न भवति, तर्हि किम् अनेन ज्ञातव्यम्? शरीरापेक्षया आत्मा अतिरिक्तः इति अनेन ज्ञातव्यम्। अन्यथा अयम् तत्र स्वर्गार्थम् यागम् कुर्यात्,
यदि शरीरमेव आत्मा इति जानाति तर्हि शरीरं नष्टं चेत् को वा अनुभविता। एवं शरीरातिरिक्तः आत्मा कश्चित् अस्ति इति तावन्मात्रं ज्ञात्वा दर्शपूर्णमासादि अनुष्ठानं यथा करोति तद्वत् ब्रह्मप्रेप्सुनापि तावदेव अनुसन्धातव्यम्। शरीरं विहाय अयं तु स्वर्गं प्राप्स्यति। स्वर्गभोग काले यादृशम् अस्य रूपं भवति, यादृशः अस्य धर्मः भवति, तत्सर्वम् इदानीम् अनुसन्धत्ते वा नानुसन्धत्ते? नानुसन्धत्ते। तद्वत् अपरमात्मत्वादि स्वरूपं यद् आविर्भविष्यति तस्य किमर्थम् इदानीम् अनुसन्धानं कर्तव्यम्? तदेव वदति तावदेव साधनानुष्ठान तत्फलयोः सिद्धे अतिरिक्त अनुसन्धाने प्रयोजनाभावात् तदविशेषाद् इहापि तथैव। ननु च अत्र यथाकृतोऽस्मिन् लोके पुरुषो भवति तथेतः प्रेत्य भवति इति विशेषवचनात् अपहतपापत्वाद्याकारेव अनुसन्धेया इति अवगम्यते। तत्र पृच्छति सिद्धान्ते इयमेव युक्तिः यथाकृतोऽस्मिन् लोके इत्येव युक्तिः। यथा क्रतुः अस्मिन् लोके पुरुषो भवति तथा इतः प्रेत्य भवति। यथा क्रतुः यत्प्रकारक उपासनवान् भवति, क्रतुशब्दस्य उपासनमर्थः यत्प्रकारक उपासनवान् भवति अस्मिन् लोके तथा इतः प्रेत्य भवति, तथा इतः प्रेत्य भवति, इतः प्रेत्य भवति अनुभवति, तत्प्रकारक अनुभववान् भविष्यति इत्यर्थः। एवञ्च अपगतपापत्वाद्याकारः किल तत्र अनुभवविषयः, अतः इदानीम् अपगतपापत्वाद्याकारः अनुसन्धेये एव इति चेत् तं यथा यथा उपासते इति उपास्य विषयत्वात् तस्य तत् उपास्य विषये यथा क्रतुरस्मिन् लोके पुरुषो भवति इति श्रुतिः उपास्य विषये किम् यद्रूपप्रकारक भगवद्विशेष्यक उपासनवान् भवति तद्रूपप्रकारक भगवदनुभवः तस्य भविष्यति इत्येव अर्थः। प्रत्यगात्मविषये उपासितुः विषये तद् नास्ति। तं यथा यथा उपासते तथैव भवति, तथैव भवति, तं यथा यथा उपासते तथैव भवति इत्यस्ति किल। तत्र सिद्धान्ते व्याख्यानं करिष्यते तथा भवति, तं यथा यथा उपासते तथा भवति, तथाविधम् अभिसंभवति अनुभवति इत्यर्थः इति तत्र लिखितमस्ति। अस्तु, अत्र समाधानम् उच्यते। प्रचक्ष्महे एवं प्राप्ते प्रचक्ष्महे इति भाष्यम्। व्यतिरेकस्तद्भावभावित्वात् न तु उपलब्धिवत् इति, न त्वेतदस्ति न तु एतदस्ति न तु उपलब्धिवत् इत्यत्र न तु इत्यस्ति किल, न तु एतदस्ति यत् ज्ञातृत्वाद्याकार एव अनुसन्धेयः इति, ज्ञातृत्वाद्याकार एव अनुसन्धेयः इति यदुक्तं तत् नास्ति, तत् नास्ति। कुतः? अस्य आत्मनः संसारदशायां मोक्षदशाय यो व्यतिरेकः सः अपहतपात्मत्वादिः अनुसन्धेयः, व्यतिरेकः अनुसन्धेयः। संसारदशायां मोक्षदशायां यो व्यतिरेकः अस्य आत्मनः संसारदशायाः इति पाठो वा? संसारदशायाम् इति अत्र पुस्तके अस्ति। संसारदशायाः मोक्षदशायां यो व्यभिचारः व्यतिरेकः अस्य आत्मनः संसारदशा वर्तते, विधिकरणशक्तिः। अस्य आत्मनः या संसारदशा तस्याः दशायाः मोक्षदशायां यो व्यतिरेकः, दशायाः दशातः इत्यस्य वा
तथा वक्त शक्य है दशाया दशा पेक्षाया मोक्ष दशायाम यह व्यतिरेक इत्यादि वक्त शक्य है प्रतियोगित्वम तत्र प्रतियोगित्वम अवधित्वम वा तत्र विभक्त्यर्थः पंचमी चेत अवधित्वम षष्ठी चेत प्रतियोगित्वम अर्थः अस्य आत्मनः संसार दशायाः मोक्ष दशायाम यो व्यभिचारः यो व्यभिचारः यो व्यतिरेकः व्यतिरेको नाम भिन्न धर्मः आत्मनः यो व्यतिरेकः मोक्षदशायां यो व्यतिरेकः यः अभावः आत्मनः अभावो नाम भिन्नधर्माधिकरणत्वम् किल आत्मनिष्ठः व्यतिरेकः आत्मनिष्ठः अभावः आत्मनिष्ठः अभावः अबोधवाप्पत्वादिस्वरूपः अबोधवाप्पत्वादिस्वरूपः सानुसन्देहः अस्य मोक्षदशायां यादृशं रूपम् तादृग्रूप उपासन वेलायां आत्मानुसंधेय इत्यर्थः कुतः तद्भाव भावित्वा तद्रूपापत्ते तद्भाव भावित्वात् तद्रूपापत्ते इति व्यतिरेकः तद्भाव भावित्वात् तद्भाव भावित्वात् तद्रूपापत्ते तत्र कुतः तद्भाव भावित्वात् तद्रूपापत्ते तद्रूपापत्ते तद्भाव भावित्वात् नाम यथाकृतरस्मिन् लोके पुरुषो भवति तथेतः प्रीत्य भवति तं यथा यथा उपासते तथैव भवति इति यथोपासनमेव हि प्राप्ति श्रूयते किं भवति तद्भाव भावित्वात् इति अपहृतपाप्मत्वादि रूपापत्तेः तथा अनुसंधान सद्भाव भावित्वा इत्यर्थः इति श्रुत प्रकाशिका अपगत पापत्वादि रूपापत्तेः तथा अनुसंधान सद्भाव भावित्वात् तथा अनुसंधानम् अस्ति चेदेव अपगत पापत्वादि भावः भविष्यति तद्भाव भावित्वात् अपगत पापत्वादि रूपापत्तेः तत्सद्भाव भावित्वात् तथा अनुसंधान सद्भाव भावित्वात् इति तदेव वदति यथाकृतुरस्मिन् लोके पुरुषो भवति तस्य व्याख्यानं करोति न च परस्वरूपमात्र विषयमेव इदम् इति वक्तुं शक्यते इदं परस्वरूपमात्र विषयकम् इति पूर्वपक्षिणा उक्तं किल तथा नास्ति प्रत्यगात्मनोऽपि उपास्यभूत परब्रह्म शरीरतया उपास्यकोटि निक्षिप्तत्वात् कारणं तु ध्येयः कारणं कीदृशम् आत्मविशिष्टं किल शुद्धं ब्रह्मन कारणं शुद्धं ब्रह्मन कारणमिति कृत्वा उपास्यकोटि प्रविष्टत्वं प्रत्यगात्मनोऽपि वर्तते परब्रह्म शरीरतया इत्यस्य व्याख्यानं तथैव जगत्कारणत्वे जगत्कारणत्वे जीवस्यापि अंतर्भूतत्वात् तस्यापि उपास्यकोटि निक्षिप्तत्वं वर्तते अतः प्रजापतिवाक्योदित अपगतपाप्मत्वादिगुणक प्रत्यगात्मशरीर शरीर परमात्म उपासनस्य तथारूपमेव प्राप्यमित्युक्तं भवति अतएव एवं कृतुरुह अमुं लोकं प्रेत्य अभिसंभवितास्मि इति वदति एवं क्रतुः एवं उपासनवान् अमुं लोकं प्रेत्य अभिसंभवितास्मि अमुं लोकम् इत्यत्र स्वर्गलोकः इति नार्थः परमपदमित्यर्थः परमपदं प्रेत्य अभिसंभवितास्मि इत्युच्यते तस्मात् प्रत्यगात्मा प्राप्याकारः एव अनुसंधेयः तत्र एवं क्रतुः अमुं लोकं प्रेत्य अभिसंभवितास्मि इत्युच्यते अत एव इत्यस्य व्याख्यानं प्राप्याकारस्य अनुसन्धेयत्वादेव हि प्राप्यचिन्तनम् उच्यते
अतएव इत्यस्य अर्थः प्राप्याकारः यतः अनुसंधेयः अतएव अभिसंभवितास्मि इत्यनेन चिन्तनम् उच्यते। अभिसंभविता अस्मि इति चिन्तयति किल सः, चिन्तन अभिलापकशब्दः अभिसंभविता इति। तस्मात् प्रत्यगात्मा प्राप्याकारः एव अनुसंधेयः, उपलब्धिवत् न तु एतदस्ति इति एकं वाक्यं, व्यतिरेकः अनुसंधातव्यः इति द्वितीयं वाक्यं, तद्भावभावित्वादि तद्रूपापत्तेः इति तद् हेतुवाक्यम्, उपलब्धिवत् इत्युक्तम् ब्रह्मोपलब्धिवत् यथा ब्रह्मोपलब्धिः विहिता यथावस्थितब्रह्मस्वरूपविषय, ब्रह्म उपलब्धिः विहिता वर्तते यथावस्थितब्रह्म किल, तत्र ब्रह्म उपलब्धिः विहिता इत्यस्ति। यथावस्थितब्रह्मस्वरूपविषय तथा आत्मोपलब्धिरपि यथावस्थित आत्मस्वरूपविषय, कर्मसु आत्मस्वरूप अनुसंधानं न कर्मांगं, ब्रह्म उपलब्धिवत् इत्यस्ति किल। तत्र ब्रह्मोपलब्धिः विहिता इत्यस्ति, ब्रह्मोपलब्धि इत्यत्र उपलब्धिशब्देन उपासनमर्थः, उपासनं विवक्षितं, यथा उपलब्धिर्नाम साक्षात्कारः न, साक्षात्कारस्तावत् विहितो न भवति। ब्रह्मोपलब्धिः यथा विहिता यथावस्थित ब्रह्मस्वरूपविषया, न तु अन्यादश ब्रह्मविषया उपलब्धिः उपास्तिः, अन्यादश ब्रह्मविषयिणी उपासना अत्र नोच्यते। यथावस्थित ब्रह्मस्वरूपविषया तथा आत्मविषयक उपासनोऽपि यथावस्थित आत्मस्वरूपविषयकमेव। अत्र प्रश्नः भवितुमर्हति, ज्ञातृत्वाद्व्याकारः असत्यः नास्ति किल, कर्मकृतः तावता असत्यत्वं नास्ति किल इति चेत्, तत्र कर्मकृतं स्वाभाविकं न, एवञ्च स्वाभाविक आत्मविषयकमेव स्वीकर्तव्यम्। किमर्थमिदम् उच्यते, ब्रह्मोपलब्धिः अस्ति किल, ब्रह्मविषयक उपासनमपि ब्रह्मणः यत् स्वाभाविकं रूपं तद्विषयकमेव भवति, ब्रह्मणः यत् कादाचित्कं रूपं तद्विषयक उपासनं तत्र नोच्यते, तद्विषयक उपासनं तु नोच्यते ब्रह्मविद्यायां, तत् नान्तर्भवतीत्यर्थः। कर्मसु आत्मस्वरूप अनुसन्धानं न कर्मार्गम् इति ग्रन्थः। तत्र पूर्वपक्षी उक्तवान् दर्शपूर्णमासादि इष्टिषु शरीरातिरिक्तः आत्मा इत्येव ज्ञायते, अनेन सर्वं ज्ञायते वा इति पृष्टं किल, तत्र समाधत्ते कर्मसु आत्मस्वरूप अनुसन्धानं कर्मांगं न भवति, यजेत स्वर्गकामः इत्यत्र कर्मानुष्ठानं फलाय विधीयते। देहातिरिक्त ज्ञातृत्वाद्याकार आत्मावगतिः कालांतरभावि फलसाधन कर्माधिकारार्थ इति तावन्मात्रमेव तत्र अपेक्षितम्। देहातिरिक्तं ज्ञातृत्वात् देहातिरिक्तत्वं ज्ञातृत्वम् इत्यादिकम् आत्मनि अस्ति, देहातिरिक्तत्वम् आत्मनि अस्ति, ज्ञातृत्वम् आत्मनि अस्ति, भोक्तृत्वम् आत्मनि अस्ति, एतावद् अवगन्तव्यम्। तद् अवगम्यते चेदेव कालान्तरभावि फलसाधन कर्म अधिकारः भविष्यति, कालान्तरभावि फलसाधन कर्म अधिकारः तदानीमेव भविष्यति इति कृत्वा तावन्मात्रमेव तत्र अपेक्षितं वर्तते इति कृत्वा न किञ्चित् अवहीनम्। तत्र तं यथा यथा उपासते तथैव भवति इत्यस्ति किल, तथैव भवति इत्यत्र तथैव अनुभवति इत्यर्थः। तं यथा यथा उपासते तथैव भवति इत्यत्रापि भवति इत्यस्य अनु इति योजनीयम्, अनुभवति इत्यर्थः। अत्र तत्त्वन्यायविचारः महान् वर्तते। तत्र इदानीं पूर्वपक्षिणा एकः अंशः चोदितः, उपास्याकारविषयकमेव इदं वाक्यम्,
उपासक विषय इदं वाक्यं नास्ति इत्युक्तं समाधाने किम् उक्तं उपासक स्वरूपमपि प्राप्यान्तर्गतम् अतः तदपि ज्ञातव्यम् इत्युक्तं तदपि ज्ञातव्यमस्ति इदानीम् एकस्य प्रश्नस्य समाधानमहं वदामि तत्र तत्र न्याये बहवः अंशाः समाधातव्याः सन्ति तत्र यादवाभ्युदये कश्चित् श्लोकः वर्तते सः श्लोकः सर्वैरपि उपादीयते बद्धं तथा भावयतां मुकुन्दम् अयत्र विच्छेदिनि कर्मबन्धे तपस्विनी तत्कृतनीति राज्य संव्रीडम् आरण्य कथा तु तत्थौ इति भगवान् दामोदरः बद्धं तथा भावयतां मुकुन्दम् बद्धं भगवन्तं तथा भावयतां दामोदरं ये भावयन्ति तेषाम् अयत्न विच्छेदि कर्मबन्धः भवति यत्नं विना कर्मबन्धः गमिष्यति दामोदरं यः अनुसंभद्दे तस्य किं भवति कर्मबन्धः यत्नं विना गच्छति तदानीं तपस्विनी तपस्विनी नाम शोककर्षिता शोकयुक्ता तपः तप आलोचने तप क्लेश कायक्लेशे तप चिन्तायां सर्वमस्ति तपस्विनी तत्कृतनीतिः शोकाक्रान्ता तत्कृतनीतिः सौव्रीडं व्रीडया सह आरण्यकथासु तत्थौ आरण्यकथासु नाम आरण्यके किल अस्ति तत्कृतन्यायः तत्कृतन्यायः आरण्यके किल वर्तते यथा कृते छान्दोग्ये वर्तते छान्दोग्यं तावत् उपनिषत् उपनिषत् आरण्यकं भवति इति अभिप्रायः तत्र कश्चित् समाधिः उच्यते प्रश्नः प्रथमतः उच्यते मया बद्धं श्लोकार्थायं वर्तते बन्धविशिष्टं भगवन्तं यः ध्यायति तस्य बन्धविच्छेदः भवति तर्हि तत्कृतन्यायस्य विरोधः इति किल अर्थः श्लोकस्य अर्थः तत् तत्कृतन्यायस्य कः विरोधः बन्धविशिष्टं भगवन्तं ध्यायति अयं तत्र मोक्षेपि तथा भगवन्तम् अयम् अनुभवति सा अनुभवः तत्र यादृशबन्धविशिष्टं भगवन्तं ध्यायति तादृशबन्धविशिष्टं स्वस्य बन्धविच्छेदः भवति चेत् स्वस्य बन्धविच्छेदः भवति चेत् कथं विरोधः स्वस्य बन्धविच्छेदः भवति चेत् कथं विरोधः अत्र विरोधाभासः अलङ्कारः बद्धं तथा भावयतां मुकुन्दम् इत्यत्र बन्धविशिष्टतया परमात्मा ध्यायते भावयताम् इत्यनेन ध्यानमुक्तम् बन्धविशिष्टतया भगवन्तं ये ध्यायन्ति तेषां कर्मबन्धविनिर्मोकः भवति अतः विरोधः शङ्कितः अयमर्थः कर्मबन्धत्यागः मोक्षदशायां भवति तथा सति बन्धविशिष्टतया अनुभवः तत्र नास्ति बन्धविशिष्टस्य भगवतः ध्यानं बन्धाभावविशिष्टतया हि अनुभवः तत्र भवति इति विरोधशङ्का समाधानं तु किं भवति बन्धविशिष्टतया अत्र ध्यानं भगवतः भवति बन्धविशिष्टतया भगवतः मुक्तिदशायाम् अनुभवः भवति अस्य हि बन्धः नश्यति अयम् इदानीं बन्धविशिष्टतया न ध्यायते एकात्मशरीरे भावात् व्यतिरेकसद्भावभावित्वात् रतोपलब्धिवति इति अधिकरणसिद्धान्तानुसारेण अयम् आत्मानम् उपास्याकारकोटौ यद्यपि निवेशयति तथापि बन्धविशिष्टतया प्रत्यगात्मानं न निवेशयति अतः इदानीमपि बन्धविशिष्टतया प्रत्यगात्मनः अनुसन्धानं नास्ति मुक्तिदशायापि बन्धविशिष्टतया प्रत्यगात्मनः
अनुभव नास्ति, प्रत्यगात्म विषये विरोध नास्ति, परमात्म विषये विरोध नास्ति। परमात्मा इदानीं दामोदरत्वेन बंध विशिष्टत्वेन ध्यायते ध्यायते, मुक्तिदशाया भी बंध विशिष्टतया सह अनुभवितुं शक्यते, तत्र विरोध नास्ति। विरोध शंका तो कथम कृता, अत्र बंध विशिष्टतया ध्यानम बंधाभावस्य अनुसंधानम इति शंका, समाधानं तावत् असमानाधिकरणत्वात् बंध बंधाभावयोः विरोधो नास्ति इति, एवं रीत्या चिंतनीयम्।